इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्य वार्ताः। कोरोना महामारीतः मृत्युम् उपगतानां गणनायै उपयुक्तं मानदण्डम् अवलम्ब्य भारतेन विश्व स्वास्थ्य संघटनस्य कार्यजातौ आपत्तिः प्रकटिता। मॉरिशस देशस्य प्रधानमन्त्री प्रवीण कुमार जगन्नाथः अद्य मुम्बईं सम्प्राप्तः। अष्टदिवसव्यापिन्यै यात्रायै सः भारतम् आगतवान्। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः अद्य मुम्बई महानगरे चत्वारिंशत्तमं हुनर हाट मेलकम् उद्घाटितवान्। दिल्ली आरक्षिबलेन जहांगीरपुरी हिंसा प्रकरणे चतुर्दश जनाः निगडिताः। अपि च असमराज्ये अद्य प्रातः बिहू समूहस्य पञ्चसदस्याः मार्ग दुर्घटनायां निधनम् उपगताः। प्रधानमन्त्रिणा मृत्युमुपगतान् आलक्ष्य शोक संवेदना प्रकटिता। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीम् अपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु। सहैव उपायत्रयस्य सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विस्तरेण। कोरोना महामारीतः मृत्युम् उपगतानां गणनाम् अवलम्ब्य भारतेन विश्व स्वास्थ्य संघटनस्य कार्यजातौ आपत्तिः प्रकटिता। अमेरिकीय समाचारपत्रे प्रकाशितं लेखमालक्ष्य स्वास्थ्यमन्त्रालयेन स्पष्टं कृतं यत् कोरोना कारणात् निधनं गतानां संख्यां सार्वजनिकं कर्तुं भारतं विश्व स्वास्थ्य संघटनेन सह सततं प्राविधिकं सहयोगं कुर्वत् अस्ति। ध्येयं यत् अमेरिकीय समाचारपत्रे प्रकाशितं लेखानुसारं भारतं महामारीतः मृतकानां संख्यां सार्वजनिकं कुर्वतः विश्व स्वास्थ्य संघटनस्य प्रयासेषु बाधाम् आपादयति। मन्त्रालयेन प्रतिपादितं यत् मृतकानां संख्याः संकलयितुं मानदण्डद्वयं स्वीकृतमस्ति। इति अवलम्ब्य विश्व स्वास्थ्य संघटनं प्रति प्रशासनेन षट् पत्राणि लिखितानि सन्ति। आधिकारिकेतर दृष्ट्या मृतक गणनां प्रस्तोतुमपि भारतेन परिपृष्टम् अस्ति। अल्पसंख्यायुतानां देशानां समानं अधिकसंख्यायुतेषु देशेषु प्रकरण संकलनस्य मानदण्डः न भवितुम् अर्हति। विश्व स्वास्थ्य संघटनेन मृतकानां संख्यां संकलयितुं सर्वे देशाः श्रेणीद्वये विभाजिताः सन्ति। अत्र भारतस्य स्थानं द्वितीय श्रेण्यां स्थापितम् अस्ति। भारतस्य अनुसारं प्रकरणानां वैधता संदिग्धा अस्ति। भारतं ब्रूते यत् विश्व स्वास्थ्य संघटनस्य प्रकरण संकलन रीति विश्वासदा अस्ति चेत् समाना एव शैली प्रथमश्रेण्याः देशेषु अपि प्रवर्तनीया। स्वास्थ्य मन्त्रालयः आश्चर्यं प्रकटयन् उक्तवान् यत् अमेरिकीय समाचारपत्रेण भारतस्य मृत्युप्रकरणानि संकलितानि, परं तेन अन्यदेशानां प्रकरणानि नैव प्राप्तानि। मॉरिशस देशस्य प्रधानमन्त्री प्रवीण कुमार जगन्नाथः अद्य मुम्बईं सम्प्राप्तः। अष्टदिवसव्यापिन्यै यात्रायै सः भारतम् आगतवान्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः निमन्त्रणं स्वीकृत्य सः भारतं समागतः अस्ति। उच्चस्तरीय प्रतिनिधिमण्डलेन चापि सः सहकृतः अस्ति। सः अप्रैल 19 दिनांके भारतस्य प्रधानमन्त्रिणा सह जामनगरे ग्राउण्ड ब्रेकिंग सेरेमनी इति समारोहे सहभागं करिष्यति। एतत् पारम्परिक औषधानां वैश्विकं केन्द्रम् अस्ति। एतदतिरिच्य सः वाराणसीम् अपि गमिष्यति। पूर्व राजदूतानुसारं मॉरिशस प्रधानमन्त्रिणः इयं यात्रा द्वयोः देशयोः सम्बन्धान् भूयोऽपि सुदृढं करिष्यति। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः अद्य मुम्बई महानगरे चत्वारिंशत्तमं हुनर हाट मेलकम् उद्घाटितवान्। सः उक्तवान् यत् केन्द्रप्रशासनेन आरब्धस्य तेजस कार्यक्रमस्य अन्तर्गतम् आगामिदिनेष् 30,000 कुशलं कार्यबलं संयुक्त अरब अमीरातं
प्रेषयिष्यन्ते। अनुराग ठाकुरः हस्तशिल्पकारान् अन्याञ्चापि कुशलान् कर्मिणः निवेदितवान् यत् ते निजकलाः निर्मित्वा ओटीटी मञ्चे स्थापयन्तु। एतद्द्वारा तेषां वस्तूनां वैदेशिक आपणेषु विक्रयणे सहायता आपादयिष्यते। दिल्ली आरक्षिबलेन जहांगीरपुरी हिंसा प्रकरणे चतुर्दश जनाः निगडिताः। गोलिका प्रहारस्य दोषी अपि अत्र सम्मिलितः अस्ति। आरक्षिबलानुसारं दोषिणः भुशुण्डिका प्राप्ता। अन्वीक्षण प्रक्रिया च प्रवर्तमाना अस्ति। इतः प्राक् दिल्ल्याः आरक्ष्यायुक्तः उक्तवान् यत् जहांगीरपुरी क्षेत्रे स्थितिः इदानीं नियन्त्रणाधीना अस्ति। आरक्षिबलं विधिव्यवस्थायाः प्रकल्पनार्थं संवेदनशील क्षेत्रेषु दृष्टिं सन्धारयति। अत्रान्तरे उत्तर पश्चिम दिल्ल्याः आरक्षि उपायुक्तेन क्षेत्रे शान्ति व्यवस्थां सुनिश्चेतुं जहांगीरपुरी महेन्द्र पार्क आदर्शनगर स्थलानाम् अमन समितेः सदस्यैः सह एका मन्त्रणा अपि समाचरिता। उपवेशनावधौ सदस्याः निज निज क्षेत्रेषु शान्ति स्थापनार्थं निवेदितवन्तः। प्रधानमन्त्री नरेन्द्र मोदी त्रिदिवसव्यापिनीं यात्राम् उद्दिश्य श्वः गुजरातं प्रस्थास्यति। श्रीमोदी तत्र गांधीनगरे विद्यालयानां कमाण्ड एण्ड कंट्रोल सेंटर इति केन्द्रे गमिष्यति। केन्द्रमिदं कृते शिक्षणाधिगम प्रक्रिया भूयोऽपि उद्देश्यपूर्णा स्यात्, तदर्थं कार्याणि समाचरति। केन्द्रस्य समीपं विद्यालयानां वर्षे 500 कोटितः अपि अधिकानि दत्त संकलनानि सुरक्षितानि भवन्ति। अथ कमाण्ड एण्ड कंट्रोल सेंटर एतेषां दत्त संकलनानां समीक्षणं करोति। एतदर्थं केन्द्रमिदं आर्टिफिशियल इंटेलिजेंस अथ मशीन लर्निंग सदृशानां अत्याधुनिक प्रविधीनां उपयोगं करोति। वार्षिक अमरनाथ यात्रायाः प्राक् केन्द्रीयः गृहसचिवः अजय कुमार भल्ला श्रीनगरे आयोजितायां मन्त्रणायां सुरक्षा प्रबन्धं समीक्षितवान्। शुक्रवासरे समाचरिते उपवेशने गृहसचिवेन सविशेषं कथितं यत् वर्षद्वयानन्तरं आयोक्ष्यमाणे अमरनाथ यात्रावधौ श्रद्धालूनां कृते सुरक्षाव्यवस्थाः सज्जताः च सुष्ठुत्वेन उपकल्पिताः स्युः। शीघ्रमेव गृहमन्त्री अमितशाह अपि समाना एव तत्र सुरक्षा समीक्षा मन्त्रणा समाचरिष्यति इति सूच्यते। श्रद्धालूनां कृते पञ्जीकरण प्रक्रिया प्रागेव प्रारब्धा। अवधेयं यत् प्रवर्तमान वर्षे अमरनाथ यात्रा 43 दिनं यावत् प्रकल्पयिष्यते। तदनु यात्रा जून 30 दिनांकतः अगस्त 11 दिनांकं यावत् संचालयिष्यते। ब्रिटिश प्रधानमन्त्री बोरिस जॉनसन अप्रैल मासस्य 21 तिथौ भारतम् आगमिष्यति। सः द्विदिवसव्यापिनीम् आधिकारिकीं यात्राम् उद्दिश्य भारतम् आयाति। ब्रिटिश प्रधानमन्त्रिणः भारतस्य एषा प्रथमा यात्रा भविष्यति। राष्ट्रपतिभवने ब्रिटिश प्रधानमन्त्रिणः स्वागत समारोहः विधास्यते। प्रधानमन्त्रिणा नरेन्द्रमोदिना सह तस्य द्वैपाक्षिक मन्त्रणा अपि भविष्यति। अत्रान्तरे सः गुजरातं चापि गमिष्यति। असमराज्ये विश्वनाथ जनपदे अद्य प्रातः बिहू समूहस्य 5 मार्ग दुर्घटनायां निधनम् उपगताः। अन्ये 7 च अत्रान्तरे व्रणिताः जाताः। प्रधानमन्त्रिणा मृत्युमुपगतान् आलक्ष्य शोक संवेदना प्रकटिता अस्ति। दुर्घटना इयं 15 राजमार्गे दुरापन्ना यदा वाहनचालकः यानसञ्चालने नियन्त्रणं परित्यक्तवान्। अन्ते मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। कोरोना महामारीतः मृत्युमुपगतानां गणनायै उपयुक्तं मानदण्डम् अवलम्ब्य भारतेन विश्व स्वास्थ्य संघटनस्य कार्यजातौ आपत्तिः प्रकटिता। मॉरिशस देशस्य प्रधानमन्त्री प्रवीण कुमार जगन्नाथ अद्य मुम्बईं सम्प्राप्तः। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुर अद्य मुम्बई महानगरे 43 हुनर हाट मेलकम् उद्घाटितवान् इति वार्ताः।